नमस्कार. शारदीय नवरात्र उत्सवाचा आज 6वा दिवस. भगवतीच्या कृपेनं आज आपण 6व्या दिवसाचा सप्तशती पाठ श्रवण करणार आहोत. सर्वांनी कृपया भगवतीचं ध्यान करत आपण पाठ श्रवण करावं. जय जय. मध्यपूर्वाचार्यवर्तमाने मंगलविशेषेण विशिष्टायां शुभपुण्यतिथौ शारदीय नवरात्र उत्सवांगभूतं संकल्पित सप्तशतीपाठाख्यङ्गरमगरीष्ये. ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीतये सप्तशतीपाठाङ्गजपे विनियोगः. ॐ नमश्चण्डिकायै. ॐ ऐं मार्कण्डेय उवाच. ॐ सावरणे सूर्यतनयो यो मनः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद्गततो मम महामायानु. ॐ नमश्चण्डिकायै. ॐ ऐं मार्कण्डेय उवाच. सावरणे सूर्यतनयो यो मनः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद्गततो मम महामायानुभावेन यथा मन्वन्तराधिपः समभूव महाभागः सावरणिस्तनयो रवेः स्वारोचिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुश्चत्रवो भूपाः कोलाविदवंशिनस्तदा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोलाविदवंशिनिर्जितः ततः स्वपुरमायातो निजदेशाधिपो भवत आक्रान्तस्य महाभागस्तैस्तदा प्रबलादिभिः अमात्यैरबलिभिरदुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपरे ततः ततो मृगया व्याजेन ऋतस्वाम्यस्य भूपतिः एकाकी हयमारुह्य जगामगमनं सतत्राश्रमभद्राक्षे द्विजवर्यः समेतः प्रशान्तमुनिशिष्योपशोभितम् तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः नितश्चेत्तश्च विचरन् तस्मिन् मुनिपराश्रमे सोचिन्तयत्तदा तत्र महत्वात् पृष्टमानसः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैर्धर्मतः पाल्यते न वा न जाने सप्रधानो मे शूरो हस्ति सदा मतः मम वैरिवशय्यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यम् प्रसादधनभोजनैः अनुवृत्तिं ब्रुवन्तेद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्वयशीलैस्तैः कुर्वद्भिः सततं व्ययम् सञ्चितस्योऽपि दुःखेन क्षयं दोषो गमिष्यति. एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः सशोक इव कस्मात् त्वं दुर्मना इव लक्षसे इत्याकर्णवचस्तस्य भूपतयः प्रणयोदितं प्रत्युवाच सुतं वैश्य प्रश्नयावनतो नृपं. वैश्य उवाच वैश्योऽहमनाङ्गुले पुत्रदारैर्निरस्तस्य धनलोमादसाधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनम् दुःखे निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किन्नु तेषां गृहे क्षेममुक्षेमं किन्नु साम्प्रतं कथं ते किन्नु सद्वृत्ता दुर्वृत्ताः किन्नु मे सुताः. राजोवाच यैर्हस्तो भवां दुग्धैः पुत्रधारादिभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसम्. वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाङ्गुले पुत्रदारैर्निरस्तस्य धनलोभादसाधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय न मे धनम् वनमभ्यागतो दुःखे निरस्तश्चाप्यन्भिः प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किन्नु तेषां गृहे क्षेममक्षेमं किन्नु साम्प्रतम् कथं ते किन्नु सद्वृत्ता दुर्वृत्ताः
यैर्निरस्तो भवां लुब्धैः पुत्रदारादिभिर्धनैः तेषु त्र्यम्बकदस्तेहमनुबध्नाति मानसम् वैश्य उवाच एवमेतद्यथा प्राह भवान् स्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दिदेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां हृदये मे निःश्वासो दौर्बलस्यञ्च जायते करोमि किं यन्नमनस्तेष्व प्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तुतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ गताः काश्चिच्चक्रतुरविश्यवार्थिनौ राजोवाच भगवन् स्वामहं प्रष्टुमिच्छामेकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ता यत्ततां विना मम त्वङ्गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः स्वजनेन च सन्तक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम स्वाकृष्टमानसौ तत्किमेतन्महाभागो यन्मोहो ज्ञानिनोरपि ममाश्रितभवत्तेषा विवेकान्धस्य मूलता ऋषुर्वाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयाश्च महाभाग यान्ति जैवं पृथक् पृथक् दिवान्दाः प्राणिनः केचिद् रात्रा बन्धा सदा परे केचिद् दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यं विन्दते न हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः ज्ञाने विहति पश्येतान् पतङ्गान् छापचञ्जुषु कर्मोक्षमोहात् मोहात् पीड्यमानानपेक्षुधा मानुषामनुजव्याघ्र साभिलाषा सुवान्तिति लोभात् प्रत्युपकाराय निन्देतां किं न पश्यसि तथापि मम तावर्ते मोह घटते निपातिताः महामाया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेशैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरम् सैषा प्रसन्ना वरदां नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच राजोवाच भगवन् गाहि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्यास्ति किन्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वम् श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर ऋषुरोवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं तदं तथा विरत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्ने तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्ये कारणवीकृते आस्तीरेशेषमुपजत्कल्पान्ते भगवान् प्रभुः तदा द्वावसरो घोरो विख्यातो मधुकैटभौ विष्णुकर्णबलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रान्तामेकाग्रहृदयः स्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णो अतुलां तेजसा प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका सिदा अर्धमात्रा सिदा नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संवृत्तिरूपान्ते जगदोऽस्य जगन्मये महाविद्या महामाया मेधा महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महेश्वरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरीस्त्वं ह्रियस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तदा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरागतिनी चक्रिणी तथा शङ्खिनी चापिनी वानभुषुण्डी परिघायुधा सौम्या सौम्यतराशेष सौम्येभ्यस्तुतिसुन्दरी परापराणां परमात्ममेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सत्सद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे मया दया त्वया जगत्सृष्टा जगत्पात्यत्यो जगत् सोऽपि निद्रावशन्येतः कस्त्वां स्तोतुमिहेश्वरः विष्णुश्शरीरग्रहणामहम् ईशान एव च कारितास्ते तोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सात्वमित्थं प्रभावैः श्वेततारैर्देवी संस्तुता
मोहयैतौ दुरादर्शा वसुरो मधुकैटभौ प्रबोधञ्च जगत्स्वामी नियतामच्युतो रघु बोधश्च क्रियतामस्यो हन्तु वेदौ महासुरो ऋषुरवाच देवं सुधा सुधा देवी तामसी तत्र वेदसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहुहृदयेभ्यस्तथो रसः निर्गम्य दर्शनेतस्थो ब्रह्मणो व्यक्तजन्मनः एकार्णवेश उज्जन्मनः उत्तस्थो च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवेशेनात्ततस्य ददृशे च मधुकैटभौ दुरात्मानावति वीर्यपराक्रमौ क्रोधरक्ते क्षणावृत्तं ब्रह्माणं जनितोद्यमौ समुत्थाय तदस्ताभ्यां युधे भगवान् हरिः वर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिवलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरस्मुक्तो प्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य तुष्टो मम अध्यावभावि किमन्येन वरेणात्र एतावद्यवृतं मया ऋषुरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गतितो भगवान् कमलेक्षरः तावान् जैनेत्रोर्वि शरीरेण परिप्लुता ऋषुरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसितयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये प्रथमः सत्याः सन्तु यजमानस्य कामाः ॐ अस्य मध्यमचरितस्य विष्णुर्ऋषेः महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थम् अर्थार्थे जपे विनियोगः ध्यानम् अक्षस्त्रक्परशुङ्गदेषु पुरुषं पद्मन्धनुष्कुण्डिकां दण्डं शक्तिमशिञ्च चर्मजलजं घण्टां सुलाभाजनम् शूलं पाशसुदर्शने च तदीयमस्ते प्रवाहप्रभां सेवे सैरिव वर्धिनीमिह महां लक्ष्मीं सरोजस्थिताम् ॐ ह्रीं ऋषुरुवाच देवासुरबोध्युद्धं पूर्णमब्धशतं पुरा महिषेऽसुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रो भून्महिषासुरः ततः पराजिताः देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशाः कसयामासुरदेवाभ्युपविस्तरम् सूर्येन्द्राग्निदिरेन्दूनां यमस्य वरुणस्य च अन्येषां च अधिकारान् स स्वयमेव अधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन भगना भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मनः महिषेण दुरात्मना एतद्वः कथितं सर्वमपराधि विजेष्टितं शरणं च प्रपन्ना स्मो वधस्तस्य विचिन्तितः इत्थं निशम्य देवानां वचांसि मधुसूदनः चकार गोपं शम्भुश्च भृगुडी कुटिलाननौ ततोऽधि गोपपूर्णस्य चक्रिणो वदनात्तदः निश्चक्राम महत्येजो ब्रह्मणश्चङ्करस्य च अन्येषां चैव देवानां शकरादीनां शरीरतः निर्गतं स महत्येजो तच्चैकं समगच्छत अतीव तेजसकूटं ज्वलन्तं विभुपर्वतं ददृशुस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्तरम् अतुलं तत्र तत्तेजस्तरपदेव शरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयं द्विषा यदभूच्छां भवन्तेजस्तेना जायते तन्मुखं याम्येन च भवन्तेषा बाहवो विष्णुतेजसा सौम्येन स्तनजोरिर्मं मध्यं च इन्द्रेण च भवत वारुणेन च जङ्घोरुणितं हस्तेजसा भुवः ब्रह्मणस्तेजसापादौ तदङ्गुल्योर्कदेशः वसूनाञ्च ग्रहाङ्गुल्यः कौबेरेण च नाशिका तस्यास्तदन्ताः सम्भूताः प्रजापत्येर्देशः नैरत्रतजगद्नेतः पावकदेशः भृगोच सन्देहोस्तेजश्रवणः वरुणस्य अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशसमुद्भवा तां विलोक्य पदं प्रापुरपरा महिषार्दिताः ततो देवा ददुस्तस्यै स्वानि स्वान्यायुधानि च शूलं शूलाद्निष्कृश्च ददौ तस्यै पिनाकधृग चक्रं च दत्तवान् कृतः समुत्पाट्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हिताशनः मारुतो दत्तवां शापं बाणपूर्णे त्रिधेषुधि वज्रमिन्द्रस्य उत्पाट्य पुरुषाधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद् गजात् कालदण्डाद्यमोदण्डं पाशं चाम्बुमतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमरूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्यैतरमजनिर्मलं क्षीरोदश्चामलं हारमजरे ददाम्बरे चूडामणिं ददा दिव्यं कुण्डले घटकानि च अर्धचन्द्रं ददा शुक्लं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेय कमलोत्तमम् अङ्गुलीयकरत्नानि समस्तास्मङ्गुलीषु च
विश्वकर्मा तदौतस्यै परशञ्चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लान पङ्कजान्मलाशुदश्चापराम् अदधज्जलधिस्तस्यै पङ्कजं चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सुरयापानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणिविभूषितम् नागाहारं तदौतस्यै दत्तेय पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैः तदा सम्मानिता नादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितन्नभः अमायताति महता प्रतिशुद्धो महानुभूत चक्षुः सकलालोकाः समुद्राश्च च कम्बिरे चचालवसुधा चेदुस्सकलाः जयेति देवाश्च मुदा तामुच सिंहवाहिनीं तुष्टपुरमुनयश्चैनां भक्तिनं रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्तुरुदायुधाः आख्यमेतदति क्रोधादाभास्य महिषासुरः अभ्यदावततं शब्दमशेषैरसुरैर्वृतः सददर्श ततो देवीं व्याप्तलोकत्रयान्त्र्यः पादाक्रान्त्यान् रघुवं किरीटोल्लिखिताम्बरा शोभिताशेषपातालां धनुर्जानिस्वरेणतां दिशो भुज सहस्रेण समन्ताद्व्याप्य संसुतां ततः प्रवव्रते युद्धं तया देव्या सुरद्विषां शस्त्रास्त्रैर्बहुधामुक्तैरादेवी दत्तिगत्तरं महिषासुरसेनानि चिक्षुराख्यो महासुरः युधे चामरैश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुधेश्वरगर्भग्राख्यो महासुरः अयुध्यदायुधानां च सहस्रेण महाहनुः पञ्चाशद्भिश्चतीर्थैरोषुलो महासुरः अयुतानां शतैश्वर्यभिनभास्करो युधेरणे गजवाजि सहस्रोभैरणैकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन् विद्युत विडालाख्यो युतानां च पञ्चाशद्भिर्तायुधैः युधस्य युगे तत्र रथानां परिवारितः अन्ये च तत्रायुधशूर्थनागहयैर्वृताः युधस्य युगे देव्याः सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दत्तिनां तथा हयानां च वृतो युद्धे तत्र भून्महिषासुरः तोमरैर्भिन्दिपादैश्च शक्तिभिर्मुसलैः सदा युधस्य युगे देव्याः खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपुशक्तेः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रशक्नुः सापि देवी तदस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तान्ना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुधुरो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेषु बहुताशनः निःश्वासान् मुञ्चेयांश्च युध्यमानारणेऽम्बिका तयैव सद्यः सम्भूता गणाश्च दशरथः युधुस्ते पुरुषभिर्विन्द्यबालाशुपट्टिशैः नाशयन्तो सुरगणान् देवी शक्तिपबृंहिताः अवादयन्तपटः न गणाः शङ्खांस्तथा परे मृदङ्गांश तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन खड्गादिभिश्च शतशोधजगान महासुरान् पातयामास चैवान्यान् घण्टास्वरलोदान् असुरान् विभाषेण अथवा चान्यान् कर्षेद केचिद्विदाग्धास्तीक्ष्णैः खड्गपातैः सदा परे विभोदिता निपातेन गदया भूषेरते वेमुष्टिकैर्जलंसेनाः केचिन्नमिता भूमो भिन्नाश्वतेन वक्षसि निरन्तरा शरौघिन विवाह केचित्रणादिरे सेनानुकारिणः प्राणान् मोचस्थितिशार्दनाः केशाञ्चित् वाहवच्छिन्ना छिन्नग्रीवा सदा परे शिरांशवेदुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घाः सरोवरे विदुर्व्यां महासुराः एकबाहुक्षिचरणा केचिद्देव्या द्विधा शिरसीपतिताः पुनरुत्थिताः नन्द्रुतश्चापरे तत्र युद्धे तुर्यलया श्रिताः कबन्दाच्छिन्नशिरसः खड्गदृष्टिवानयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पतितैरसरागाश्वैरसुरैश्च सुन्दरा अगम्या सा भवत् तत्र यत्रा भूत्समाहरणः शोणितौगा महानद्यस्तद्यस्तत्र वसुश्रुभुः मध्ये चासुरसैन्यस्य वारणासुरवादिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्ने क्षयमधावन्यस्तरणारुमहाचयं स च सिंहो महानादमसुरयं मृतकेसरः शरीरेभ्यो ग्रामीणामसूर्यविचिन्वति देव्यागणैश्च तैस्तत्र कृतं युद्धं तथासुरैः यथेषां देवाः पुष्पवृष्टिमुनिभिः मार्कण्डेयपुराणे सावर्णिके वन्वन्तरे देवी महात्म्ये द्वितीयः सत्याः सन्तु यजमानस्य कामाः ॐ ऋषुरुवाच ओं निहन्यमानं तत्सैन्यमलोक्यमहासुरः सेनांचक्षुरः कोपाद्ययो योद्धमधाम्बिकां सदेवीं शरवर्षेण ववर्ष समरेसुरः यथा मेरुकुले शृण्वन्तोयवर्षेण कोयदः तस्य चित्वा ततो देवी लीलयैव चुरोत्कला जगानतुर्गान् वानैर्यन्तारं चैव वाजिनां
चिच्छेद च धनुस्तद्यो ध्वजं चाति समुच्छ्रितं विव्याध च भगात्रेषु छिन्न धन्वा नमाशुकैः सच्छिन्न धन्वा विरतो हताशो हतसारथिः अभ्यलाभ तदां देवीं खड्गधर्मधरो स्वः सिंहमारुत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजगाम भुजे सव्य देवीमप्यति वेगवान् तस्या खड्गो भुजं प्राप्य बभार नृपनन्दनः ततो जग्राह शूलं सोकोपाद ऋणलोचनः चिक्षेप च ततस्तत्तो भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिर्मूलाम्बरः दृष्ट्वा तदा पदच्छूलं देवी शूलमुञ्चत तेन तच्च ददानीतं शूलं स च महासुरः हते तस्मिन् महावीर्ये महिषश्च ममुदौ आजगाम गजारूढश्चामरस्थितार्जुनः सोऽभिशक्तिं मोचात देव्यास्तां विकादुदं हुङ्काराभिहतां भूमौ पातयामास निशुभ्रः भग्नां शक्तिं निपतितां दृष्ट्वा चिक्षेप च चिक्षेपजामरशूलं बाणैस्तदभिसाच्चिन्द तदस्य समुत्पत्त्या गजकुम्भान्तरे स्थितः बाहुयुद्धेन तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तस्मान् नागान् महिङ्गतौ निधाते समृद्धो प्रहारैरदारुणैः ततो वेगात् समुत्पत्त्या निपत्य मृगारिणा करप्रहारेण शिरश्चामरश्च पदग्रदम् उदग्रश्च रणे देव्या शिला वृक्षादिभिर्हतः दन्तरेशैव करादश्च निपातितः देवी कृता गदापादैश्चूर्णयामास चोद्धतं भास्करं बिन्दिपालेन बाणैस्ताम्रं ददान्तकम् उग्राश्च मुग्रवीर्यं च तथैव च महाहनु त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्या शनाकायात् पातयामास वैशिरः दुर्धरं तुलमुखं शोभोशरेर्निन्नेयमक्षयम् एवं सङ्ख्यीयमानेतो स्वसैन्ये महिषासुरः माहिषेन स्वरूपेण त्रासयामासुराङ्गणान् कांश्चुत्तुण्ड प्रहारेण अक्षरक्षेपैस्तथापरान् लाङ्गूलिताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिद्दपरान्नादेन भ्रमणेन च निश्वासभवनेनान्यान् पातयामास भूतले निपात्य प्रमथानि कवभ्यतापसूरः सोमहन्तुं महादेव्या गोपञ्चक्रे ततोऽम्बिका सोऽपिकोपान् महावीर्यक्षरक्षन्नमहीतलः शृङ्गाभ्यां पर्वतान् चिक्षेप जननाद च वेगभ्रमण विक्षुन्नामहीतस्य विशरित लाङ्गुलेन हतश्चाब्धिप्लावयामास सर्वतः जतशृङ्गं विन्नाश्च खण्डं खण्डं विरोधनाः श्वासान्निदास्ताशतशो निपेतुर्नभसोचराः इति क्रोधसमात्मा च मापदन्तं महासुरं दृष्ट्वा सा चण्डिका कोपन्तदा यरुदाकरोत् सा क्षिप्त्वा तस्य वैपासं तं भवन्तमहासुरं तत्याज्यमायिचं रूपं सोऽपिबुद्धो महावृधे तदस्य मो भवत्सद्यो यावत् तस्याम्बिका शिरः छिनत्ति तावत्पुरुषः खड्गपाणिरदृश्युतः तत एवाशु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततोऽस्तो भून्महाविजः करेण च महाशिंवन्तं च कर्षजगर्ज च कर्षतस्तु करं देवी खड्गेन निरगृद्धत ततो महासुरो भूयो मायिजं मुपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं शराद्रं सः क्रुद्धा जगन्माता चण्डिकापनमुत्तमं ततो पुनः पुनश्चैव जहासा ऋणलोचना निनर्जा सरस्वोर्वीर्यमदोत्तः विषाणाभ्यां चिक्षेपचण्डिकां प्रतिपूदनान् साधितान् प्रीतांस्तेन चूर्णयन्ति शूरोद्गरैः उवाच तं साधितान् प्रीतान् चूर्णयन्ति शूरोद्गरैः उवाच तं मदोद्भूतमुखरागाकुलाक्षरं देव्युवाच गर्ज गर्ज क्षणं मूढमुदयावत् पिबाम्यहं मया त्वयि हतेत्रैव गर्जिष्यन्त्याशु देवताः ऋषुरुवाच एव मुक्ता समुत्पत्त्यो सारूढा तं महासुरं पादेनाग्रम्य कण्ठे च शूलेनैरवतारयत ततस्सोऽपि बलाक्रान्तस्त्वयानय मुखात्तदा अर्धनिष्क्रान्तैवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्तैवासौ युध्यमानो महासुरः तया महाजना देव्या शिरच्छित्वा निपातितः ततो हा कृतं सर्वं दैत्यसैन्यन्दनासुतः प्रहर्षं च परञ्जगमुः सकला देवतागणाः तुष्टपुष्टासुरा देवीं सह दिव्यैर्महर्षिभिः जगुरगन्धर्वपतयो नन्दुश्चाप्सरो गणाः मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये तृतीयः सत्याः सन्तु यजमानस्य कामाः ओम ऋषुरुवाच शक्रादयस्तु गणान् यतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तान् दुष्टवः प्रणतिरम्रशिरोधरां सा वाग्भिः प्रहर्षप्रभोद्गमचारुदेहाः देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेव गणशक्तिशक्तिसमूहमूर्त्या तामम्बिकामखिलदेव महर्षिपूज्यां भक्त्यान्नदास्म सुविदधातु शुभानिशानः यस्याः प्रभावमतुलं भगवानन्दो ब्रह्मा हरश्च नहि वक्तुमलं बलं च सा चण्डिका किल जगत्परिपालनाय नाशाय चाशोभयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भवनेषु लक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजन प्रभवस्य लज्जा तान्त्वान्नता स्म परिपालय देवि विश्वम् किं वर्णयाम तव रूपमचिन्त्यमेतत् किञ्चाति वीर्यमसुरक्षयकारि भूरि
किंचाहवेशि त्रितानि तवादीयानि सर्वेषु देवेषु देवगणादिकेषु हेतुः समस्त जगतां त्रिगुणापि दोषैर् नद्यायसे हरिहरादिरप्यपारा सर्वाश्रयाखिलमिदं जगदं शभूतं व्याकृतायि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुतान् समुदीर्णेन तृप्तिं प्रयाति सकलेषु मुखेषु देवी स्वाहा शिव मोक्षार्थिवीरमुनिविदस्त समस्त दोषैर्विद्याजिता भगवती परमायि देवी शब्दात्मिकासु विमलर्किजुषान्निदान मुद्गीतरम्य पदपाठपदाञ्च देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्थिहन्त्री मेधाशि देवी विदिताखिल शास्त्रसारा दुर्गाशि दुर्ग भवसागर नौरसंगा श्रीयकैटभारि हृदयैककृतादिवासा गौरीत्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रवर्तमात्करुषातःपि विलोक सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भृगुडीकराद मुद्यच्च शाङ्कसदृशच्छवियन्न सद्यः प्राणान् मुमोच महिषस्तदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन देवि प्रसीद परमा भवती भवाय सद्यो विनाशयसि गोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतं नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि रचसीदति बन्धुवर्गः धन्यास्त एव निवृतात्मजभृत्यदारा तेषां सदाभ्युदयदा भवती प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्मा नित्यादृतप्रतिदिनं सुकृती करोति परञ्चान्ति च ततो भवती प्रसादात् लोकत्रयेऽपि फलदानं देवि तेन ननु देवि तेन दुर्गे स्मृता हर्षि भीतिमशेषजन्तो स्वस्थैः स्मृतामतिपतिव शुभान् ददासि दारिद्र्य दुःख भयहारणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता एभिर्हतैर्जगदुपैति सुखं ददयिते कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किन्न भवती प्रकरोति भस्म सर्वासुरान् निर्यत्वैनोषि शस्त्रं लोकान् प्रयान्ति रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति देष्वैदेषु साध्वी खड्गप्रभानिकरविस्फुरणैः श्लोकैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागता विलयवं शुभदिन्दुखण्ड योग्यानन्तव विलोकयतान्तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यवतुल्यमन्यैः वीर्यं च हन्तृषु तदेव पराक्रमाणां वैरिष्वपि प्रकटिदेवतया त्वयेत्थं केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्ट्वा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यवेददखिलं रिपुनाशनेन त्रातन्त्वया समरमूर्धनितेऽपि हत्वा नीतारिवं रिपुगणा भयमप्यपास्तो अस्माकमन्मदसुरारिभवन्नमस्ते शूलेन वाहिनो देवी पाहि खड्गेन जाम्बिके घण्टास्वनेन न पाहि चापज्यानि स्वनेन च प्राच्यां रक्ष प्रतीचां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तदेश्वरि सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते ज्ञानि जात्यन्त घोराणि त्रैरक्षास्मां सदा भुवन् खड्गशूलगदादीनि यानि शास्त्राणि तेऽम्बिके करवल्लभ संगीनि तैरस्मान् रक्ष सर्वतः ऋषुरुवाच एवं सुदासुरैर्दिव्यै ध्रुवैरनन्दरोद्भुवैः अर्चिता जगदां धात्री तथा गन्धारुलेपनैः भक्त्या समस्तैर्दिशदैः दिव्यैर्धूपैस्तुधूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच व्रियतां त्रिधा सर्वे तस्मत्तोऽभिवाञ्छितम् देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयन्यः शत्रुरस्माकं महिषासुरः यदि चापि वरोधेयस्त्वयास्माकं महेश्वरी संस्मृता त्वन्नो हिंसेता परमापदः यश्च मस्तर्वेरेभ्यस्त्वां स्तोष्यत्यमदानने तस्य वित्तर्विभवै धनधारादिसम्पदा वृद्धये स्मत्प्रसन्ना त्वं भवेधा सर्वदाम्बिके ऋषुरुवाच इति प्रसाद्या देवैर्जगदोर्थे तदात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हितान् ध्रुव इत्येतत्कृतं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रये दयिनी पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् बधाय दुष्टदैत्यानां तथा शुम्भनिजुम्भयोः रक्षणाय च लोकानां देवानाम् उपकारिणी तच्छृणुशोभया आख्यातं यथावत् कथयामि ते ह्रीं ओं मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये चतुर्थः सत्याः सन्तु यजमानस्य कामाः अस्य उत्तमचरितस्य रुद्र ऋषिः स महासरस्वती देवता अनुष्टुप् छन्दः भीमा शक्तिः भ्रामरी बीजं
सूर्यस्ततपं सामवेदस्वरूपं श्रीमहासरस्वती प्रीत्यर्थं कामार्थे जपे विनियोगः ध्यानं घण्टाशूलहलानिशं कौतले चक्रन्दनुसायकं हस्ताब्जैरदरीन्द्रनन्दविलसच्छेदां सुतुल्यप्रभा गौरीदेहसमुद्रवान् त्रिजगदामाधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ॐ क्लीं ऋषुरुवाच पुराशुम्भुम्भाभ्यां सुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हतामतफलाश्रयान् तावेव सूर्यतान्तर्वतधिकारं तथेन्दवं कौबेरमथयाम्यं च चक्राते वरुणस्य च तावेव वनन्दिं च चक्रुर्वल्लिकर्म च ततो देवा विनिर्धृता भ्रष्टाचाः पराजिताः धृताधिकारास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं समस्मरन्ति पराजितां तयास्माकं वरोदत्तो यदा पुच्छसुराखिलाः भवतान्नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मृतिं देवा हिमवन्तं नगेश्वरं जगमुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुः देवाऊचुः देवी महादेवी शिवायै नमः नमः प्रकृत्यै भद्रायै नियता प्रणता स्मृता रौद्रायै नमो नित्यायै गौर्यै धात्रे नमो नमः ज्योत्स्नायै चैन्द्ररूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतामृत्यै सिद्ध्यै कूर्म्यै नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्येत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शांतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सुदन्तस्यै व्याप्त्यै देव्यै नमो नमः चितिरूपेण या कृष्णमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः सुदासुरय्य पूर्वमविष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु जापदः या साम्प्रतं चोद्धत दैत्यदापितै रस्मा विदिशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्तिनः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषुरुवाच एवं स्तवाभियुक्तानां देवानां तत्र पार्वती स्नातोऽभ्यायेतो ये जाह्नव्यान् नृपनन्दन सा प्रवृत्तान् सुरान् शुभ्रभवद्भिस्तूयते शरीरकोशतश्चास्या समुद्भूता प्रवीक्षिवा स्तोत्रं ममैतत्क्रियते शुभमदैत्यनिराकृतैः देवैः समयते समरे निशुम्भेन पराजितैः शरीरकोशाद्यतस्याः पार्वत्या निःसृताम्बिका कौशिके समतेषु ततो लोकेषु गीयते
तस्यां विनिर्गतायान्तो कृत्स्ना भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं विपुराणां सुमनोहरं ददर्शयन्तो मुण्डश्च वृत्त्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता सातीव सुमनोहरा काप्यास्ते श्रीमहाराज भासयन्ति हिमाचलं दैवता दृक्वचिद्रूपं दृष्टं केन चिदुत्तमं न्यायतां काप्यसो देवी गृह्यतां च असुरेश्वर स्त्रीरत्नमतिजार्विङ्गी द्योतयन्ती दिशस्त्रिया साततिष्ठति दैत्येन्द्रतां भवान् द्रष्टुमर्हति यानि रत्नानि मजोमवजाश्वादीनि वै प्रभो त्रैलोक्येषु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पार्यातदृश्चायं तथैवोच्चैः श्रवाहयः विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीत् वेदसोद्भुतं निधिदेश महापद्मस्समानितो धनेश्वरात् किञ्जल्गिरीं ददौ चाब्जरमालां म्लानपङ्कजां छत्रं देवारुणङ्गेः काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदानाम शक्तिरिशत्वया हृदा पाशस्सलिर्राजश्च भ्रातुस्तव परिगृहे निशुम्भश्चाब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निजौ च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्यारुतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषुरोवाच निशम्येति वचः शुम्भस्तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरं इति चेति च वक्तव्या सा गत्वा वचनान्म यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशे शोभने पाञ्चदेवी तत्प्राहश्लक्षणं मधुरया गिरः दूत उवाच देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यारि स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वस्यान्यशेषतः तथैव गजरत्नं च हृतं देवेन्द्रवाहनं क्षीरोदपसरोद्भूतमश्वरत्नं ममामरैः उच्चैः श्रवसं तत्प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु उरगेषु च रत्नभूतानि भूतानि नायमय्येव शोभने स्त्रीरत्नभूतान् त्वां देवीं लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभयो वयं मां वां मानुजं वापि निशुम्भमुरुविक्रमं भजत्वं चञ्चलाङ्गपाङ्गी रत्नभूता शिवय्यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिगृह्यतां मृयो ऋषुरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्विदाजगौ दुर्गा भगवती भद्रायै दन्धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया ऋषुरुवा इत्युक्ता सा तदा देवी गम्भीरान्तस्विता जगौ दुर्गा भगवती भद्रायै दन्धार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्रयोदितं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत् क्रियते कृतं श्रूयतामल्पबुद्धित्वा प्रतिज्ञाया कृता पुरा यो मां जयति सङ्ग्रामे यो मे दर्पव्यपोहति यो मे प्रतिफलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महाबलः मां जित्वा किञ्चिदेनात्र पाणिं गृह्णातु मे दूत उवाच अविलिप्तासि मैवन्त्वं देवी ब्रूहिं मागधः त्रैलोक्ये कः पुमांसृष्टे अग्रे शुम्भनिशुम्भयोः रक्षणाय च अन्येषामपि दैत्यानां सर्वे देवा हिनवयुधि तिष्ठन्ति सम्मुखे देवी किं परस्त्री त्वमेकिका इन्द्राद्यास्तथा देवास्तत्सुरेशानशयुगे शुम्भादीनां विदन्तेजां स्त्रीप्रियास्ति सम्मुखं सात्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षणनिर्धूत गौरवामागमिष्यसि देव्युवाच एवमेतद्वलिशुम्भो निशुम्भश्चापि तादृशः किं करोमि प्रतिज्ञामि यदनालोचना पुरा सत्वं गच्छ मयोक्तं ते यदेतत्सर्वमादृतः तदा चक्ष्वा सुरेन्द्राजयुक्तं करोतु यत् मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये पंचमहास्त्याः सन्तु यजमानस्य कामाः ओम ऋषुरुवाच इत्याकर्णवशो देव्या सदूतो वर्षपूरितः समाजश्च समागम्य दैत्यराजाय विस्तरा तस्य दूतस्य वाक्यमाकर्ण्या सुरात्तः सक्रोधः प्राहदैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनासु त्वं सैन्यपरिवारितः तामानय बलादुष्टां केशाकर्षणविफलां तत्परित्राणतः कश्चिद्यतिवोत्तिष्ठते पुनः सहन्तव्यो वरो वापि यक्षो गन्धर्व एव वा ऋषुरुवाच तेनाज्ञप्तः सदस्यीकृतं सदैत्यो धूम्रलोचनः वृतश्यष्ट्या सहस्राणां तृणां तृतयौ सदृष्ट्वा तां ततो देवीं दुहिनागरसंस्थितां मणिशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलन्यामेष केशाकर्षणविफलां देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्वेषि मामेव ततः किं ते करोम्यहं ऋषुरुवाच इत्युक्तः सोऽभ्यधावतामसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म सा चकाराम्बिका तदा
अथकृतं महासैन्यमसुराणां तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तदा शक्तिपरश्वतैः ततो दुःकोपात् कृतवानादं सुभैरवं पपातासुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्या चाधरेणान्यान् जगान समासुरान् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी तथा दलप्रहारेण शिरांशि कृतवान् कृतर्व विच्छिन्नबाहुसरतः कृतास्तेन तथा परे पपोजकोष्ठादन्येषां केसराः क्षणेन तद्बलं सर्वं क्षयन्नीतं महात्मना तेन केसरिणा गोपिना श्रुतवातमसुरं देव्या नियतं धूम्रलोचनं बलं चक्षैतं कृष्णं देवी केसरिनाथः चुकोपदैत्याधिपति शुंभ प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डं लौ महासुरौ हे चण्ड हे मुण्डपदैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सासमान् यदा मृगु केशेष्वाग्निशमद्वा वा यदि वः संशयो युधि तदा शेषाद्वै सर्वैरसुरैः विनिहन्यतां तस्यामदायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागं गदां पदवा गृहीत्वा दामिकाम्बिकां मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये षष्ठः इदमिन्द्र प्रतिहव्यं गृभाय सत्याः सन्तु यजमानस्य कामाः ओम ऋषुर्वाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डो पुरोगमाः चतुरङ्गबलोपेता युधरद्गद्गदायुधाः ददृशुस्ते ततो देवीमीशब्दासां व्यवस्थितां सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुं मध्यमं चक्रुरुद्यताः आकृष्टजापाशितरा तथा नियतत्समीपगाः ततः कोपञ्चकारोच्चैरम्बिका तानरीन्दति कोपेन चास्या वदनवशे वरणभवत्तदा भृगुडीकुटिलातस्यादनाटफलकादितं कालीकरालवदनादिनिष्क्रान्ताशिपाशिनी विचित्रखटवाङ्गधरा नरमाला विभूषणा दीपिचर्मपरिधाना शुष्कवंसातिभैरवा अतिविस्तारवदना जिह्वारणभीषणा निमग्ना रक्तनयना नादा पूरितदिङ्मुखा सा वेगेनापतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणां मुपक्षे भवद्बलं पार्ष्णिग्राहाङ्कुशग्राह यद्घण्टासमन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणा तथैव योगद्गुरवैरथं सारविनाशः निक्षिप्य वक्ते दशदैश्चरपयन्ति भैरवम् एकं जग्राह केशे ग्रीवेषु जग्राह केशेषु ग्रीवायाम् अभिचापरम् पादेनाक्रम्य जैवान्यां पुरुषान्यमुपोधयत नैतमस्तानि शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राह हर्षादशने बलिनान्दिवि बलिनान्तरं सर्वसुराणां दुरात्मनां ममर्दापक्षेच्चान्यानन्यांश्चात् तारयन्तदा अशिनान्यता केचित् खडवाङ्गदायुधाः जगुर्विनाशमसुरातन्ताग्राभ्यतासुधा क्षणे तदलं सर्वमसुराणान्तरनिपातितं दृष्ट्वा चण्डोऽपि रुद्रावताङ्कालिभीषणां सर्ववर्षै महाभीमैर्नाक्षिन्तां महासुराः ताडया छादयामास ग्रैशं चित्तैः सहस्रिणः तानि जगरान्येकानि विषमानान्तर्मुखं भूरिसार्कविमाने सुभोगनिर्मलं ततो जहासात् विचारयं भैरवनादिने काली करालवदना दुर्दर्शनोज्ज्वला उत्थाय च महाशृङ्गं देवी चण्डपधावत गृहीत्वाचा शिखेषु शिरस्ते नाशनाच्छिनत अथ विण्डोऽभ्यतावत्तां दृष्ट्वा चण्डं निपातितं द्युमप्युपादयद्भूमो साखटकाभिहतमृषा हतशेषं ततस्सैन्यं दृष्ट्वा निर्मं निपातितं मुण्डञ्च सुमहावीर्यं दिशो भेजे भयातुलं शिरश्चण्डश्च काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टः स्वमिश्रमभ्येत्य चण्डिका मया तवो त्रिपुरतौ चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावचः यस्मात् चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति दुरोगे ख्याता देवी भविष्यति मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सप्तमः सन्तु यजमानस्य कामाः ओम ऋषुर्वाच चण्डे च निहते दैत्ये मण्डे च पुनिवार्ते बहुलेषु खेते सुरेश्वरः ततः कोपपराधीन चेता शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानाम् अतिदेशः अद्य सर्वोदये दैत्या शिरशीतिरुदायुधाः कम्बूनां च तुरशीतिनिर्यान्तु स्वगुणैर्वृताः कोटिवीर्याणि पञ्चाशतसुराणाङ्कुराणि वै शतङ्कुलानि धौलानां निर्गच्छन्तु ममाज्ञया कालकादौर लामोर्या करिकेया सदासुराः युद्धाय सद्या निर्यान्तो आज्ञया तरिता मम इत्याज्ञाप्या सुरपति शुम्भो भैरवशासनः निर्जगान महासैन्यः सहस्रैर्बहुभिरतः आयान्तञ्चण्डिका दृष्ट्वा तत्सैन्यमधिभीषणं जास्वने पूरयामास ददृणी गगनान्तरं ततः सिंह महानादावतिवद्गतवान् नृप घण्टास्वनेन तान्नादमम्बिका चोपगुरुं भूयत धनुर्जासिंह घण्टानां नादापुरगतिमुखा निनादेर्जिगे भीषणैः काली जिज्ञे विस्तारितारिणा तन्निनादमुपसृत्य दैत्यसैन्यैश्चतुर्दिशं देवी सिंहस्तदाकाली शिरोशैः परिवारिताः एतस्मिन्नन्तरे भूमविनाशाय सुरद्विषा हवायामरसिंहानामतिवीर्यबलान्वितः ब्रह्मेश गुह विष्णुनां तथेन्द्रस्य शक्तयः शरीरेभ्यो विनिष्क्रम्य
तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिरसुतां योद्धुमायुः हंसयुक्तमानाग्रे साक्ष्यसूत्रकमण्डलुः आयाता ब्रह्मणशक्तिर्ब्रह्माणि इत्यभिधीयते माहेश्वरी वृषारूढा त्रिशूलपरधारिणी महाहिमलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याय योदैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर गरुडोपरि संस्थिता शंख चक्र गदाचारं खड्ग हस्ताभिपायौ यज्ञवाराह वतनं रूपय्या बिभृतौ हरेः शक्ति स्थाप्यायौ तत्र वाराहीं बिभृति तनु नारसिंहे त्र्यम्बस्य बिभृति सदृशं वपुः प्राप्ता तत्र राक्षेप क्षिप्त नक्षत्रं मुनिः वज्रहस्तात् दैवेन्द्री गजराजोपरि स्थिता प्राप्ता सहस्र नयना यथा शक्रस्तथैव सा तदा परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यतामसुरा शीघ्रं प्रीत्याह चण्डिका तद्दोदीशरिनात्व विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्रिपुरा शिवाश्यतनिनानि सा चाह धूम्रधीर्णभीषणमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भन् शुम्भन् च दानवानतिगर्भितौ निजान्यदानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयातपातानं यदि जीवतो विच्छतो बलाबले पादत चेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छतु शुम्भोत्रो तदा गच्छतु शुम्भोत्रो बलाबले पादते भवन्तो युद्धकाङ्क्षिणः तदा गच्छतु सुप्यन्तो पश्चिमाः पिशिते नमः यतो नियुक्तो दौतेन तया देवा शिव स्वयं शिवदूतीतु लोकेऽस्मिन् ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातमहासुराः अमर तथा प्रथमवृष्टिभिः ववर्षरुद्धामर्षातां देवी ममनारयः सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वतान् चिच्छेदमुक्तेर्मेषुभिः तस्या कृतस्लाकाली शूलवासविदारितान् खटवाङ्गपोतिदांश्चारीन् कुर्वती विचरत्तदा कमण्डलजलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि जागरोच्छत्रु येनेन स्मृधावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जगार कौमारी तथा शक्त्यादिगोपना ऐन्द्रिकवशपातेन शतशो दैत्यदानवाः पेतुर्विदार्ताः पृथिव्यां हृदिरोगप्रवर्षिणः तुण्डप्रहार विध्वस्ता दंष्ट्राग्रक्षतवक्षसः वारा नखैर्विदारितांश्चान्यान् वक्षयन्ति महासुरान् नारसिंहे च जाराजो नादापुरनदिगम्बरा चण्डाट्टहासैरसुराः वेदो पृथिव्यां प्रतिदांस्तांश्च खादातसादुला इति मातृगणं वर्धयन्तम् महासुरान् दृष्ट्वाभ्युपायै विविधैर्देशु देवादिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्यायै वृद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पुत्रस्य शरीरतः समुत्पतति वेदिन्यां तत्प्रमाणो महासुरः युधशक्त्या महासुरः ततश्चैन्द्रियस्वैद्रेण रक्तबीजपतारित कुलशेना हतश्चासु बहुशुश्रावशोणितं समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषाजातास्तद्वीर्यबलविक्रमाः ते चापयुधस्तत्रपुरुषा रक्तसम्भवाः समं मातृविरुक्तिर्यं शस्त्रपातादिभीषणं पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्तु जाता सहस्रजः वैष्णवी समरे चैनं चक्रेणाभिजगानो गदयाताडयामास ऐन्द्रियतमसुरेश्वरं वैष्णवी चक्रविन्दस्य रुद्रस्रावसम्भवैः सहस्रश जगद्व्याप्तं तत्प्रमाणैः महासुरैः शक्त्या जगान कौमारी वाराही चतुर्धाशिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदयादित्यस्त्रेवा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्या हतस्य देहा बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तो व्यस्तेन सञ्चतशोऽसुराः तैश्चासुराक्षरसम्भुतैरसुरैः सकलं जगद व्याप्तमासीत् त्रयोदेवा भयमाजग्मुरुत्तमं तान् विषन्नांसुरान् दृष्ट्वा चण्डिका प्राहसत्वरम् उवाच कालीं चामुण्डे विस्तीर्णं वदनं गुरु मच्छस्तवा सम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीक्षत्वं वक्त्रेणानेन भक्षयन्ति च ररणे तदुत्पन्नान् महासुरान् एवमेष क्षयन्दैत्यः क्षीणरक्तो भविष्यति भक्षमाणा स्वयाचोग्रान्योत्पत्त्यञ्चापरे इत्युत्पातां ततो देवी शूलेनाभिजगानदं मुखेन काली च गृहे रक्तबीजशिशोनिदं ततो सा वा जगानाथ गतया तृगण्डिका निजाश्चापेतनञ्चक्रे गदा पत्वर्पिकामुवि तस्या हतस्य देहात्तु बहुशुश्रावशोणिदं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतिष्ठति मुखे समुद्रदायश्च रक्तपातान् महासुराः तांश्च खादाति चामुण्डा बहुशुश्रावशोणिदं देवी शूलेन वज्रेण बाणेन शिवेष्टभिः जगानयुक्तबीजं चामुण्डा पेदशोणिदं समवातमहेवस्ते शस्त्रसंग्रमादः निरक्तश्च महिपाल रक्तबीजो महासुरः ततस्ते हर्षमधुरो वापुस्तिर्दशान् ध्रुव तेषां मातृगुणो जातो नरसास्त्रिमतोद्धतः मार्कण्डेय पुराणे साबरनिके वनवन्तरे देवी महात्म्ये अष्टमः सत्याः सन्तु यजमानस्य कामाः। ओम राजो वाचो विचित्रविधवाक्य
भगवता भगवन् भवतां देव्या सिद्ध महात्म्यं रक्तबीजपदाश्रितं भूयशेषां हंसोतम रक्तबीजनिपात्रे चकार शुम्भो यत्कर्मो शुम्भश्चात्को पुनः ऋषुरुवाच चकार गोपमुदलं रक्तबीजनिपात्रे शुम्भाश्रवण शुम्भश्च हतेष्वन्येषावे हन्यमानं महासैन्यं विलोक्या पुरुषमुद्वहन् अभ्यदामन् शुम्भोत मुख्या ऋषेणया तस्या कृतस्तापृष्ठे बाष्पयोश्च महासुराः सन्तष्टौषधरागृद्धान् देवी उपायुः अजगाम महावीर्य शुम्भो वसुपति सुरः यहं शुम्भोऽपि अजगाम महावीर शुंभो सुवनेन्द्रः यहंतुंजन निकाकोपात रुद्वा युद्धंतु मातृभिः ततो युद्धमधिवासी देव्या शुंभन शुंभयोः शरवर्षमधिवोग्रं मेघयो दिवोग्रसुलोः चिच्छेदास्ता च रामसाभ्यां चण्डिका स्वसोत्करैः तारयामास रङ्गेषु शस्त्रो वेदशुरेषु निशुम्भं रङ्गटकं जन्मजाताय सुप्रभम् अताडयन् निशुम्भं देव्या वाहनमुत्तमं ताडिदेवा हरदेवी क्षुरं प्रेणाशिमुत्तमं निशुम्भश्च निशुम्भश्चाचित्सर्वजात्पष्टचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिं जिक्षेपसमुद्राः तां प्रसिद्धाचक्रे चक्रेणां मेघदुधागतां गोपात्मातुं शुम्भोतो शूलं जग्राह दानवः आयान्तं मुष्टिपातेन देवी चाप्यचूर्णेन अविद्यातग्रां सुविक्षेपतृण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता तदा पुरुषहस्तन्तम् आयन्तं दैत्यपुङ्गवं देहास्ते देवी बाणोवैरवातेन भूतले तस्मिन् निपतिते भूमोऽंशं मे भीमविक्रमे भ्रातयतीव संवृतो प्रयो हन्तुमम्बिकां सरथस्तस्तुधात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरुकुलैर्व्याप्या शीशं पवो नमः तमायान्तं समालोक्य देवी शङ्खमुपादेव जा शब्दं चाभिर्धनुषश्चकारातीव दुस्तहं पूरयामास गगोभोञ्जघण्टास्वरेण च समस्तदैत्यसैन्यानां तेजोपदभिदायिना ततः सिंहो महानादैस्तैर्यो महावदैः पूरयामास गणम् गान तथैव दिशो दशा ततः काली समुत्पत्य गगनं क्ष्मामतारयद कराभ्यन्तर्निरादेन प्राक्षरास्तेतिरोहिताः अट्टाट्टहास वशिवं शुभदूतीशकारः तैः शब्दैरसुरास्त्रेषु शुम्भकोपम्बरं येयु दुरात्मतिष्ठतिष्ठति व्याजहाराम्बिका इदान् तदा जयेत्य विहितं देवैराकाश संस्थितैः शुम्भेनागत्या शक्तिर्मुक्ता ज्वलातिभीषणा आयान् देवन्यकूटाभासाविरस्तामहोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातविश्वरोचितवान् रमणीपदे शुम्भमुक्ताञ्चला देवी शुम्भस्तत्प्रहिताञ्चला चिच्छेदुसरेरुग्रे सहस्रशोऽसृजः ततः साचण्डिकाग्रद्धा शूलेनाभिजगानदं सतताभिहतो भूमोर्चितो निबबाधः ततो निशुम्भः सम्प्राप्य चेतनामात्तकारुकः आजगानशरदेवीं कालीं केसरिणं तदा पुनश्च कृत्वा बहुनां वेदन्विजयेश्वरः चकरायुधेन निर्दयश्चादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गार्तनाशिनी चिच्छेद्देवी चक्राणी सुशरे सायकांशदान् ततो निशुम्भो वेगेन गदामाला हे चण्डिकां अभ्यदावत मेहन्तं दैत्यसैन्यसमारुतः दस्यापतदेवा शूकितां चिच्छेद चण्डिका खड्गेन शीतधारेण स च शूलं समाददे शूलहस्तं समायान्तं शुम्भमराकुलं ऋषिविद्यादिशूलेन वेगाविद्येर्चण्डिका भिन्नस्य तस्य शूलेन हृदयान्यस्ततो वरः महाबलो महावीर्यस्तिष्ठेति पुरुषोपतन् तस्य निष्क्रामतो देवी पुनस्य सुरवत्तदः शिरश्चिच्छेद खड्गेन ततो सा उपतद्भुवि ततः सिंहश्च खादोग्रं नंश्राक्षन्मशुरोधरान् असुरांस्तां तथा काली शिवदूती तथा परान् कौमारी शक्ति निर्भिन्नाकेषु नेषुरमहासुराः ब्रह्माणि मन्त्रभूतेन त्वयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना वेदसुधापरे वाराहीतन्नघातेन केचिद्रुणीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवाः कृताः वज्रेण चैन्द्रहस्ताग्रविमुक्तेन सुधापरे चिकेचिद्रुणे रोगुरा केचित् नष्टा महाबाध भक्षदाश्चापरे काली शिवदूती मृगादिपैः मार्कण्डेय पुराणे सावर्णिके वनमन्तरे देवी महात्म्ये दश नवमः सत्याः सन्तु यजमानस्य कामाः ॐ विशुरवाच गृहमन्यं दृष्ट्वा भ्रातरं प्राणसंविदं हन्यमानं रञ्जय वशुम्भकृतो ब्रवीद्विदः बलाबले वदुष्टे त्वं मातुर्गे गर्भमावः अन्यासां ब्रह्माश्रित्य युद्धेशे जातिमानिनी देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्चैता दुष्टमयेव विशन्तो मद्विपूरयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखादयं तस्या देव्या स्तनौजग्मुरेकैवासीत् तदाम्बिका देव्युवाच अहं विभूत्या बहुवीर्यरूपैर्विलासिता तत्समृतं मयेकवनिष्ठाभ्यजुस्थिरो ऋषुरुवाच तदा प्रववृते युद्धं देव्याः शुम्भश्च चोभयोः पश्यतां सर्वदेवानां सुराणां च दारुणं शरवर्षैः शास्त्रैः सुधारुणैः तयोर्बुद्धभूद्भूयो सर्वलोकभयङ्करं दिव्यान्यस्त्राणि शतकर्मूलयान्यसाम्बिका भवञ्जयतेन्द्रस्तत्रतिघातकर्तृभिः मुक्तानि तेन शास्त्राणि दिव्यानि परमेश्वरी भवञ्जयदेवोग्रहुङ्कारोच्चारणादिभिः ततश्चर शतैर्देवीमाच्छादयत्सूसुतः सा विदत्कुपिता देवी धनुश्चिच्छेद्विचेषुभिः छिन्ने धनुष दैत्येन्द्रस्तथा शक्तिमसाददे चिच्छेद देवी चक्रेण ततः खड्गमुपादाय शतचन्द्रं च भानुमद अभ्यदावत् तां देवीं दैत्यानामधिपेश्वरः
तस्यापत देवासुर खड्गंचिच्छेद चंडिका धनुर्मुक्तै सतिश्चार्मये बाणैश्चर्मजालकरावलम् अश्वांशपातयामास संसारधिनासः हताश्वददादित्यच्छिन्नधर्माभिसार्भिः देवराहं दुरङ्गोरवम्बिका निधनोदिताः चिच्छेद चिच्छेदावतस्य मुद्गरनिषदैश्रैः तदापि सोऽभ्युदापत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्या संसादया देवी दलेनो रस्यमानेन तलप्रहाराभिहतो निपपात महीदले सदैत्यराज सहसा पुनरेव तिरोत्थिनः उत्पत्त्यैश्च प्रगुरुह्योच्चे देवीं गगनमासिनः तत्रापि सा निराधारा निर्दण्डिका निर्दङ्खे तदा दैत्यश्चण्डिका च परस्परं चक्रुतः प्रथमं सिद्धमुनिविस्मयकारकम् ततो निर्दंसितां कृत्वा तेन अंबिका सह उत्पाट्य भ्रामयामास चिक्षेप धरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगवान् अभ्यदावत दुष्टात्मा चण्डिका निधनेत्यया तमायान्तं ततो देवी सर्वदैत्यजगणेश्वरं जगत्याम्बा दयावास भित्वा शूलेन वक्षसि निरन्त सकतासु पद्मातोर्व्यां देवी शूलाग्रवीक्षितः चारयन् तदा प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगस्वास्थ्यमतीवापनिर्मलञ्चाभवन्नभः उत्पातमेघः सुरकाये प्रागासंश्लेषणयोः सरितो मार्गवाहिन्यस्तदा संस्तृतपादते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्नहते तस्मिन् गन्धर्वादग्धं जगुः अवादयन्तपणहान अपादयन् सुदेवान्येन्द्रस्थाप्सुरोगणाः मोहो पुण्यास्तावता सुप्रभो बोध्यवाग्रः मार्कण्डेय पुराणे धापनविकरणं देवी महात्म्ये दशमः सत्याः सन्तु यजमानस्य कामाः ओम ऋषुरवाच देव्या हते तत्र सुरे महादेव्या हते तत्र महासुरेन्द्रे सेन्द्रासुरावर्णि पुरोगमास्तां कात्यायनी दुष्टवरिष्ठलाभान् विकाशवक्त्राब्ज विकाशदाशाः देवी प्रपन्नार्थे हरे प्रसीद प्रसीद मातर जगदोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं तमेश्वरी देवी चराचरस्य आधारभूता जगदस्वमेकामही स्वरूपे निदर्शनासि अपां स्वरूपस्थितया त्वये तत्ताप्यायते कृष्णमरण्यवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य वीरं परमाशिमाया सम्मोहितं देवी समस्तवे तत्त्वं वै प्रसन्ना विमुक्तिहेतुः विद्या समस्ता सबदेवी वेदाः समस्ताः सकला जगत्सु त्वयैकया पूरितमं वये तत्काते सर्वपरापरोक्तिः सर्वभूतायिता देवी भुक्तिमुक्तिप्रदायिनी त्वं सुधा स्नेकावा भवन्तु वरमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य विद्वंसते सर्गापवर्गदे देवी नारायणी नमोऽस्ते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्य वरदोषक्ते नारायणी नमोऽस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्ते सृष्टि स्थिति विनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोऽस्तुते शरणागत दीनार्थ परित्राणपरायणे सर्वस्यार्थे हरे देवी नारायणी नमोऽस्ते हंसयुक्त विमानस्ते ब्रह्माणी रूपधारिणी कौशाम्भः क्षरिके देवी नारायणी नमोऽस्ते त्रिशूलचन्द्रायधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोऽस्ते मयूरगुणवृते महाशक्तिधरे नभे कौमारी रूपसंस्थानी नारायणी नमोऽस्ते शंख चक्र गदाशारं गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमोऽस्ते गृहीतोग्र महाचक्रे नमस्ते वराह रूपिणि शिवे नारायणी नमोऽस्ते नृसिंह रूपेण उग्रेण हन्तु दैत्यान्वितोद्यमे त्रैलोक्यात्राण सहिते नारायणी नमोऽस्ते किरीटिनि महावज्रे सहस्रनयनोज्रे वृत्रप्राण हरेश्चन्द्रे नारायणी नमोऽस्तुते वृत्रप्राण हरेश्चन्द्रे नारायणी नमोऽस्तुते शिवदूती स्वरूपेण हतदैत्य महाबले घोर रूपे महारावे नारायणी नमोऽस्ते दौष्ट्राकरालभदे शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणी नमोऽस्ते लक्ष्मीरज्जे महाविद्ये श्रद्धे पुष्टिस्वते ध्रुवे महारात्रि महामाये नारायणी नमोऽस्ते 2 मिनिटं थांबे लक्ष्मीरज्जे महाविद्ये श्रद्धे पुष्टिस्वते ध्रुवे महारात्रि महामाये नारायणी नमोऽस्तुते महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रि महामाये नारायणी नमोऽस्ते मेघे सरस्वती वरे भूतिवा प्रविदामसि नियते त्वं प्रसीदेशे नारायणी नमोऽस्ते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्रायिनो देवी दुर्गे देवी नमोऽस्ते एतत्रेव धनं सौम्यं लोचत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमोऽस्ते ज्वालाकराल मृत्युग्रहवशेषाधुरसूदनं
सा घंटापातुनो देवी पापेभ्यो नसुदानिव असुरासुरभृतापङ्कश्चर्चितस्ते करोज्ज्वलः शुभाय खड्गो जति भवतो चण्डिके त्वान्नदाभयं रोगानशेषानमहंसुदुष्टादुकामान् सकलानि भीष्टान् त्वामाश्रितानां न विबन्धनानां त्वामाश्रितायाश्रयतां प्रयन्ति एतत्कृतं यत्कदनं त्वयाद्यो धर्मत्यां देवी महासुराणां रूपैरणैकैर्बहुधात्मवृद्धिं कृत्वाम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेषु वाद्येषु वाक्येषु जगातुदन्या ममत्वगर्तेति महान्धकारे विभ्रामयत्ते तदीव विश्वं रक्षांशेत्रोग्रविशाश्च नागायत्रारयोतस्य बलानि यत्र दावानलो यत्र दाब्जमध्ये तत्र सिद्धात्वं परिभाष विश्वं विश्वेश्वरितं परिभाष विश्वं विश्वात्मिकाधारयसि विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः देवी प्रसीद परिपालयरोरिभिदेर नित्यं यथा सुरफलात् तनैव सत्यः पापानि सर्वजगदां प्रशमन्नयासोत्पातपातहितां सुमोपसर्गान् प्रणतानां प्रसीदत्वं देवीश्वार्जः श्री त्रैलोक्यवासिनामिद्ये लोकानां वरदा भव देव्युवाच वरदाहं सुरगणामरण्यं मनसेच्छत तं व्रतं प्रयच्छामि जगताम् उपकारकं देवा ऊचुः सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरविनाशनं देव्युवाच वै वस्वदेन्द्रे प्राष्टे अष्टाविंशतिमेवे शुम्भोर्शुम्भश्चैवान्या उत्पच्छेते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याय धनिवाहिनी पुनरप्यते रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तां सुदानवान् भक्ष्यन्त्याश्च दानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिभिः कुसुमोमाः ततो मां देवता स्वर्गे मर्त्यलोके जमानवाः स्तुवन्तो व्याहरिष्यन्ति सततं दत्तरक्तदन्तिका भूयश्च सतवार्षिक्यामनाभिष्टामनम्बसि मुनिभिः समुसदा भूमौ सम्भविष्याम्ययोर्या ततस्य तेन नेत्राणां निरीक्षिष्याम्यहं मुनिं कीर्तयिष्यन्ति मनुजाशदाक्षे विधिमान्ततः ततोऽहमखिलं लोकमात्मदेह समुद्भवैः भरिष्यामि सुराशाकैराविष्टे प्राणधारकैः शाकम्भरीति विख्यातं तथा यास्याम्यहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति यत् पुनश्चाहं यदाभिमो रूपं कृत्वा दुर्गादेवीति तन्मे नाम भविष्यति पुनश्चाहं यदाभिमो रूपं कृत्वा हिमालये रक्षांशि वक्षयिष्यामि मुनीनां त्राणकारणा तदा मां मुनयः सर्वे स्तोष्यन्त्या नम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा अरुणाख्यस्त्रैलोक्ये महाबालां धरिष्यति तदाहं भ्रामरमरूपं कृत्वा सङ्ख्ये यशन्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरं भ्रामरीत्यमान् लोकास्ता शोष्यन्ति सर्वतः इत्थं यदा यदा वा दादानमुत्था भविष्यति तदा तदा उदर्याहं करिष्यामि निरसंशयं मार्कण्डेयपुराणे सावर्णिके महात्म्ये एकादशः सत्याः सन्तु यजमानस्य कामाः ॐ ऋषुरुवाच देव्युवाच ये विस्तभेश्च मा नित्यं स्तोष्यते अस्त्वमायिनः तस्याहं सकलां बाधां शमयिष्यामि संशयं मधुवैरवनाशं च महिषासुरघातनम् कीर्तयिष्यन्ति एतद्वदवधं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमं न तेषां दुष्टुरग्निञ्चित् दुष्कृतोत्थानजापदः भविष्यति न दारिद्र्यं न च वेष्टवियोजनं शत्रुभ्यो न भयं तस्य दश्युतो वानराजितः न शस्त्रानतो योगात् कदाचित् सम्भविष्यति तस्मान् ममेतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्तेयनं महद उपसर्गानशेषां स्तो महामारी समुद्भवान् तथा त्रिविधोत्पादं महात्म्यं शमयेन्मम यत्र इदत्पठ्यते सम्यं नित्यमायतने मम सदा नितद्विमोक्ष्यामि सान्निध्यं तत्र मे सिद्धं बलिप्रदाने पूजाया अग्निकार्ये महोत्सवे सर्वं ममेतन्माहात्म्यम् उच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजामिता कृतां प्रतीक्षिष्याम्यहं प्रीत्या वह्निहोमं तदा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यानुमतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वाबाधा विनिर्मुक्तो धनधान्यसमन्वितः मनुष्योपत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं तदा चोत्पत्तयः शुभाः पराक्रमञ्च युद्धेषु जायते निर्भयः पुमान् रिपवः संशयं यान्ति कल्याणं चोपपद्यते नन्दते जकुलं पुंसां महात्म्यं शृणुयान् मम उपसर्गाशमं यान्ति गृहपीडाश्च दारुणाः महात्म्यं मम शृण्वता शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने गृहपीडासु योगरासु महात्म्यं शृणुयान् मम उपसर्गाशमं यान्ति गृहपीडाश्च दारुणाः दुःस्वप्नं च दृष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्गातभेदे चन्द्राणां मैत्रीकरणमुत्तमं दुर्वृत्तानां शेषानां बलहानिकरं बलं रक्षोभूतपिशाचानां पठनादेव नाशनं सर्वन्मुमैतन्माहात्म्यम्
मम सन्निधिकारकं पशुपुष्पार्घ्यधूपैश्च गन्धद्यूपैस्तथोत्तमैः मे प्राणाम्भोजनैर्हो वै प्रोक्षणीयैर्हर्निशम् अन्यैश्च विविधैर्भोगैर्वृदानैर्वत्सलेन या प्रीतिर्मे क्रियते सास्मिन् सुकृतुच्चरिते श्रुते श्रुतं हरति पापानि तथा रोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु शरदन्यन्मे दुष्टदैत्यनिबर्हणम् तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तुतयोयाश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतस्तातो यच्छन्दुष्मामतिम् अरण्ये प्रान्तरे दावाग्निपरिपालितः दस्युभिर्वादशून्ये गृहीतो वापि शत्रुभिः सिंहं व्याघ्रान्नयतो वा वने वा बृहत्तिभिः राज्ञा वृद्धेन जात्यप्तो वध्यो वन्नगो वा अघूर्णितो वा वातेन स्थितः पोते महार्णवे पतत्तु चापि शस्त्रेषु सङ्ग्रामे वृषदारणे संग्रामे भृशदारुणे सर्वाबाधासु घोरासु वेदनाभ्यर्थितो विवा स्मरन् ममैतश्चरितं नरो उच्चेत संकला मम प्रभावात् सिंहाद्यादश्च वैरिणः सदा दूरादेव पलायन्ते स्वर्धश्चरितं मम ऋषुरवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतां सर्वदेवानां तत्रैवान्तरधीयतो ते विदेवा निराकरङ्का साधिकाराण्यथा पुरा यज्ञभागभुजः सर्वे चकुरुर्विण्यः तारयाः दैत्याश्च देव्यान्हिते शुम्भे देवरिवोधि जगद विध्वंसके तस्मै महोग्रे विक्रमे शुम्भे न महावीर्येशया पातालमायुः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम् तये तन्मोयते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं दुष्टावृत्तिं प्रयच्छति व्याप्तं ते तत्सकलं ब्रह्माण्डं मनुजेश्वर महादेव्या महाकाली महामारी स्वरूपया सैवकाले महामारी सर्वसृष्टिर्भवत्यया स्त्रीलिङ्गरोधि भूतानां सैवकाले सनातनी भवकाले नाम सैव लक्ष्मीर्वृद्धिप्रदाभे सैवाभावे तदा लक्ष्मीर्विनाशायोपजायते सुधा सम्पूजिता पुष्पैर्गन्धधूपादिधृता ददाति वित्तं पुत्रांश मतिं धर्मे तदा शुभा मार्कण्डेय पुराणे सापरणिके मन्वन्तरे देवी महात्म्ये द्वादशः सत्याः सन्तु यजमानस्य तो ऋषुरुवाच ते तत्ते कथितम्भूप देवी माहात्म्य उत्तमम् एवं प्रभावा सा देवी एदन्धार्यते जगत् विद्यात्मैव क्रियते भगवद्विष्णुमायया तया त्वमेष वस्य वैश्यस्य तथैवान्यविवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैः महाराज शरणं प्रवेशति आराधिता सैव नृणां भोगस्वर्गापवर्गता मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथस्य नराजवः प्रणिपत्य महाभागं तं ऋषं संशितपुरं निर्विण्णोऽसि वत्वेन राज्यापहरणेन च जगाम सद्यस्तपचे स च वैश्यो महामुने सन्दर्शनार्थमम्बाया नदीपुरिणमाश्रितः स च वैश्यस्तपस्तेपे देवी सूक्तं परं जपन् तौ तस्मिन् पुरिणे देव्या कृत्वा मूर्तिं महीमयीम् अर्हणाञ्च कृतस्तस्या पुष्पधूपाग्नितर्पणैः निराहारौ यदा आत्मानौ तन्मनस्कौ समाहितौ ददतुस्थौ परिचैव निजगात्रासु गुक्षितम् एवं समाराधयतोस्त्रिभिर्वर्षैर्यदात्मनोः परिदुष्टादिगद्रात्रि प्रत्यक्षं प्राह चण्डिका देव्युवाच यत्प्रार्थ्यते त्वया भूप त्वया च कुरुन्नर मत्तस्तप्राप्यतां सर्वं परिदुष्टाददामिते मार्कण्डेय उवाच ततो वव्रे दुर्भो राज्यमविभ्रंशन्ने धर्मणि अत्रैव राज्यं हतशत्रुबलं बलात् सोऽविवैश्यस्ततो ज्ञानं वव्रे निर्विण्णमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतकारकम् देव्युवाच स्वल्पैरोहो विरन्द्रपते स्वं राज्यं प्राप्स्यते भवान् हत्वारि पुनस्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्मदेवात्मतः सावर्णिको वरुणाम भवान् भविष्यति वैश्यवर्यस्त्वया यश्च वरोस्मत्तो विवाञ्छितः तं प्रयच्छामि संसिद्धिर्भव ज्ञानं भविष्यति मार्कण्डेय उवाच इति तत्पादयोः देवी यथाभिलषितं वरं बभूवान्तरिता सद्यो भक्त्या ताभ्यां भूमिष्ठुता एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षवः सूर्याजन्मसमासाद्य सावर्णिर्भवितामनुः इति तत्पादयोः देवी यथाभिलषितं वरं बभूवान्तरिता सद्यो भक्त्या ताभ्यां भूमिष्ठुता एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षवः सूर्याजन्मसमासाद्य सावर्णिर्भवितामनुः क्लीं ओम मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये त्रयोदशः सत्याः सन्तु यजमानस्य कामाः ओम ह्रीं हृदयाय नमः ओम चं शिरसे स्वाहा ओम ह्रीं शिखायै वोषड ओम कां कवचाय ओम ऐं नेत्रत्रयाय वड ह्रीं चण्डिकायै अस्त्राय फट ओम खड्गिनी शूरिणी घोरागदिनी चक्रिणी धा शंखिनी चापिनी वानाभूषणी मृगायुधा हृदयाय नमः ओम शूलेन वायुनो देवी वायु करके इंजाम्बिके घंटासनेन नपाये चापज्जानिस्वनेन च शिरसे स्वाहा ओम प्राच्यां रक्षपति च चण्डिके दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्धसेश्वरी शिखायै वोषड ओम सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि अत्यन्त घोराणि दैरक्षास्मामुदाहुं कवचायुः ओम खड्गशूलगदादीनि यानि चास्त्रान्तेऽम्बिके करपल्लव सङ्गीनि तैरस्मान् रक्ष सर्वतः नेत्रत्रयाय वोषड
ओम सर्वस्वरूपे सर्वशक्ति समन्विते अहेभ्यस्त्राय देवी दुर्गे देवी नमोस्ते करतल करपृष्ठाभ्याम् अस्त्राय फट ओम विद्युद्दाम समप्रभां मृगपति स्कंदस्थितां भीषणां कन्याभिः करवालखेटविलसद्दस्ताभिनासेवितां हस्तैश्च करगदारि खेटविशिखां शापं गुणं धरणीं बिभ्राणामनदात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे ओम अहम रुद्रे वित्तस्तर्चस्य सूक्तस्य भागां ब्रह्मजे आदिशक्तिर्देवता त्रिष्टुप्छन्दः द्वितीया जगति श्रीजगदम्बा प्रीत्यर्थे सप्तशतीजपान्ते जपे विनियोगः ओम अहम रुद्रेभिरवसो विश्चराम्यहमादित्यैरुत विश्वदेवैः अहम मित्रावरुणो भाभिवर्म्यहमिन्द्राग्निः अहमश्विनो भा अहम सोममाहनसं विवर्म्यहं द्रष्टारमुतभूषणं भगम् अहं ददामि द्रवीणं हविष्मते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्री संगमानि वसूनां चिकित्से प्रथमाय ज्ञानां महादेवाव्य पुरुत्रा भूरिस्तात्रां भूर्यः वेशयन्ति मया सोन्नमत्यो विपश्यति अप्राणीति यैनं शृणोत्युक्तम् अमन्तवो मान्तौ वक्ष्यन्ति श्रुतिश्रुतश्रद्धिवन्ते वदामि अहमेव स्वयमिदं वदामि दुष्टं देवेभिरुतमानुषेभिः यं कामये तन्तामुग्रं गृह्णोमि तं ब्रह्माणं तवृषन्तं सुमेधाम् अहं रुद्राय धनुरातनो विब्रह्म विशेषरवे हन्तावु अहं जनाय समतं कृणोम्यञ्जावः पृथिवी याति वेशा अहं सुते पितरमस्य मूर्धन् मम योनिरप्स्वान्तसमुद्रे ततो वितिष्ठे भुवनानु विश्वोतामुञ्जां वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवहाम्यानभोमाना भुवनानि विश्वा परोधि वा परयेना पृथिव्यै तावती महिला सम्बभूव सिद्ध्यै नमः इति मालान् नत्वा जपेद महासरस्वत्यादिरूपे चित् सदानन्दमये त्वं ब्रह्मविद्यावाप्त्यर्थं वयं सर्वदा ध्यायामः इत्यर्थानुसन्धानपूर्वकं नवार्णमन्त्रम् अष्टोत्तरशतवारं जप्त्वा ओम या ठिकाणी सप्तशतीचा पाठ संपन्न झालेला आहे। सर्व श्रोतृवर्गाला सर्व यजमानांना भगवतीचा आशीर्वाद कृपा प्राप्त व्हावी आणि लवकरात लवकर या संकटातून निरसन व्हावं अशी भगवतीच्या चरणी आपण विनम्र प्रार्थना करतो आणि झालेली सेवा भगवतीच्या चरणी समर्पित करून या ठिकाणी पूर्ण विराम